ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಸಹನಾವವತು ಸಹನೌ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂಕರವಾವಹೈ ತೇಜಸ್ವಿನಾವಧೀತಮಸ್ತು ಮಾ ವಿದ್ವಿಷಾವಹೈ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಓಂ ಭದ್ರಂ ಕರ್ಣೇಭಿಃ ಶೃಣುಯಾಮ ದೇವಾಃ ಭದ್ರಂ ಪಶ್ಯೇಮಾಕ್ಷಭಿರ್ಯಜತ್ರಾಃ ಸ್ಥಿರೈರಂಗೈಸ್ತುಷ್ಟುವಾಗುಂಸಸ್ತನೂಭಿಃ ವ್ಯಶೇಮ ದೇವಹಿತಂ ಯದಾಯುಃ. ಸ್ವಸ್ತಿ ನ ಇಂದ್ರೋ ವೃದ್ಧಶ್ರವಾಃ ಸ್ವಸ್ತಿ ನಃ पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ॐ शान्ति शान्ति शान्तिः. ॐ यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु. अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय. ॐ शान्ति शान्ति शान्तिः. ॐ मेधा देवी जुषमाणा न आगात् विश्वाची भद्रा सुमनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदधे सुवीराः. त्वया जुष्ट ऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीहृतत्वया. त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे. मेधाम् इन्द्रो दधातु मेधां देवी सरस्वती. मेधां मे अश्विनावुभावा धत्तां पुष्करस्रजा. अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः. दैवीं मेधा सरस्वती सा मां मेधा सुरभिर्जुषताग स्वाहा. आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या. ऊर्जस्वती पयसा पिन्वमाना सा मां मेधा सुप्रतीकाजुषन्ताम्. ॐ शान्ति शान्ति शान्तिः. ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदम्. विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिम्. विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति. पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्. नारायणं महाज्ञेयं विश्वात्मानं परायणम्. नारायण परो ज्योतिरात्मा नारायणः परः. नारायण परं ब्रह्म तत्त्वं नारायणः परः. नारायण परो ध्याता ध्यानं नारायणः परः.
यच्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यधोमुखम् अधो निष्ट्यापितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगुम् शिलाभिस्तुलम् प्रत्याकोशसन्निभम् तस्यान्ते सुषिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्यणूपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमः स्वराट् ऋतगुम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्तिः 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 ॐ सङ्गच्छध्वम् संवदध्वम् संभो मनांसि जानताम् देवा भागै यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समितिः समानि समानम् मनः सह चित्तमेषाम् समानम् मन्त्रमभिमन्त्रयेव समानेन वो हविषा जुहोमि समानेव आकूतिः समानि हृदयानि वः समानमस्तु वो मनो यथा वस्तु सहासति ॐ शान्तिः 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 ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु।